मे भम च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे बाल्किमा च मे दार्घमा च मे वृद्धं च मे वृद्धि च मे जुदनेन कृपान्तां मा सत्यं च मे श्रद्धं च मे जगच्च मे धनं च मे विषमं च मे महच्च मे क्रीडा च मे मोदा च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जुदनेन कृपान्तां मा ऋतं च मे मृतं च मे यच्मं च मे नमय च मे जीवात् च मे दीर्घायुतं च मे नमितं च मे भयं च मे सुखाश्च मे सुदिनं च मे जनेन गर्भान्तां मा जन्ता च मे धरत च मे क्षेम च मे धृतिश्च मे विषमं च मे महच्च मे सविश्च मे जात्रं च मे सोच मे प्रसोच मे शिरंच मे लयस च मे जनेन कल्पान्तां संच मे मयश्च मे प्रियंच मे नुकाम च मे काम च मे सौमन च मे भगश्च मे द्रविणंच मे भद्रंच मे श्रेयश्च मे वसीयश्च मे जसश्च मे जनेन कल्पान्तां ऊर्ग च मे सुनिता च मे पयाश्च मे रसाश्च मे घृतंच मे मधुश्च मे सगद च मे सपति च मे विष्टिश्च मे जैत्यंच मे औषधियंच मे जनेन कल्पान्तां रायश्च मे पुष्टंच मे पुष्टिश्च मे प्रभोच्च मे प्रभोच्च मे पूर्णंच मे पूर्तरंच मे कुयवंच मे चितंच मे अन्नंच मे जनेन कल्पान्तां वितंच मे वेदंच मे भूतंच मे भविष्यंच मे सुगंच मे सुपत्यंच मे हृदिश्च मे रदिश्च मे कृपतिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पान्तां ब्राह्याश्च मे जावाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियंगवच मे रावच मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसुराश्च मे जनेन कल्पान्तां असमाच मे मृत्तिकाच मे गिरयच मे प्रवताश्च मे सिकताश्च मे वनस्पतियंच मे हिरण्यंच मे श्यामंच मे लोहंच मे शीसंच मे त्रिपुंच मे जनेन कल्पान्तां अग्निच मे इंद्रच मे सोमच मे इंद्रच मे सविता च म इंद्र च मे सरस्वती च म इंद्र च मे पूखा च म इंद्र च मे बृहस्पति च म इंद्र च मे जनेन